Namah Sarvebhya. Good evening, everybody. A warm welcome to all of you to the Sapphic Weekend Talks. Today, we have with us Srimati Ojasi Parameshwaran, who will be delivering her talk on Sri Aurobindo's essays on Gita on the topic Sri Arvindena Virachiteshu Gita Nibandeshu Vartamanah Vishishta Gunah. Before we begin, let's get introduced to our speaker of the evening. As Srimati Ojasi Parameshwaran will speak in Sanskrit, I shall introduce her in both the languages. Srimati Ojasi Parameshwaran अभियांत्रिक शिक्षणे स्नातक पदवीं स्वीकृत्य संगणक अभियंत्री रूपेण पुणे नगरे इन्फोसिस संस्थायां तत्पश्चात् च लंडन नगरे कार्यं कृतवती अस्ति। यूनाइटेड किंगडमतः रंगमंचीय कलासु संशोधनाधारितं स्नातकोत्तरं शिक्षणं सा स्वीकृतवती अस्ति। अंतर्राष्ट्रीय स्तरे बहुषु मासिकेषु वार्तापत्रेषु च तस्याः 25 कलाविषयक निबन्धाः प्रकाशिताः सन्ति। 20 वर्षाणां कालावधौ शास्त्रीय कथक नृत्यस्य आभारते यूरोप अमेरिका देशेषु नैकान् कार्यक्रमान् अपि तयाः कृताः सन्ति। 2005 तमे वर्षे अरविन्दाश्रमे तथैव 2009 तमे वर्षे ऑरोविल मध्ये सा नृत्य प्रस्तुतिं कृतवती। गुजरातस्य गांधीनगरे श्री अरविन्द केन्द्रे सा बहुभ्यः छात्रेभ्यः कथक नृत्यस्य प्रशिक्षणं ददाति स्म। गतः 10 वर्षेभ्यः तस्याः भगवद्गीतायाः अभ्यासः अस्ति। गीतायाः 700 श्लोकान् कण्ठस्थीकृत्य सा हाउ टू मेमोराइज भगवद्गीता हैप्पीली क्विकली क्रिएटिवली इति पुस्तकं लिखितवती। तत्पश्चात् गीतानुरागवशात् सा संस्कृतेन सम्भाषणं कर्तुम् आरब्धवती। गतवर्षे सा कविकुलगुरु कालिदास विश्वविद्यालयतः संस्कृत साहित्य वार्ष विषयकीं स्नातक परीक्षायाम् उत्तीर्णवती। गतमासे तया मराठी भाषायां लिखितानां 51 कवितानां पुस्तकं प्रकाशितम् अभवत्। सा बाल्यावस्थातः श्री अरविन्दाश्रमं ऑरोविल नगरं च आगच्छन्ती अस्ति। सा श्री अरविन्दस्य पूर्णयोगस्य अनुसर्त्री अस्ति। अद्यत्वे सा गुजरातस्य गान्धीनगरस्थे श्री अरविन्द केन्द्रे श्री अरविन्द विरचितान् गीता निबन्धान् अनुसृत्य साप्ताहिकं वर्गं चालयति, संस्कृतमपि पाठयति। अद्य सा श्री अरविन्देन विरचितेषु गीतानिबन्धेषु वर्तमानः विशिष्टगुणाः इत्यस्मिन् विषये अस्मान् बोधयिष्यति। Srimati Ojasi Parameshwaran did her Bachelor of Engineering from Pune and is a former software professional in Infosys Pune and in an MNC in London. She did her Master of Arts in Dance Research from Surrey University in UK and is the writer of numerous articles published in international journals and newspapers on Indian dance, culture and values. She is a former classical Kathak danseuse, having performed in India, UK as well as in the USA. In 2005, she gave her dance performance at Sri Aurobindo Ashram and at Auroville in 2009. As a former Kathak teacher, she has taught numerous children and adults at Sri Aurobindo Center, Gandhinagar, Gujarat. Srimati Ojasi Parameshwaran has been studying Bhagavad Gita for the last 10 years. She memorized its 700 shlokas and is the author of the unique book titled How to Memorize Bhagavad Gita Happily, Quickly, Creatively. She is known for speaking simple Sanskrit fluently. Last year, she completed BA in Sanskrit Literature from Kavikulaguru Kalidasa University, Nagpur. In her exam, she wrote all her answers in Sanskrit language. Last month, a book of 51 Marathi poems written by her was published. She has been visiting Sri Aurobindo Ashram and Auroville since her childhood. Today, she is an ardent follower of Sri Aurobindo's integral yoga. She conducts weekly classes on Bhagavad Gita in the light of Sri Aurobindo and at Sri Aurobindo Center, Gandhinagar, Gujarat. She also teaches Sanskrit to a variety of students, adults, youth, and professionals. Today, it is an immense pleasure to have you with us, ma'am. With this, I'll hand over the session to you. धन्यवादाः
उपासिका भगिनी, सर्वेभ्यः मम हार्दाः नमस्काराः। वयं जानीमः यत् श्वः अस्माकं गुरुः भगवान् अस्माकं हृदयस्थं मित्रं श्री अरविन्दः इत्यस्य जन्मदिवसः अस्ति। अतः भवन्तः सर्वे ये अत्र आगताः सन्ति, श्री अरविन्दाश्रमीयाः, ऑरोविल्वासिनः, गीतानुरागिणः, संस्कृतानुरागिणः, भवद्भ्यः सर्वेभ्यः जन्मदिवसस्य शुभकामनाः। श्री अरविन्दस्य जन्मदिनात् एकदिनपूर्वम् एव अत्र व्याख्यानं दातुं मम कृते अवसरः दत्तः अस्ति। एतदर्थम् अहं श्रीमान् सम्पदानन्द मिश्रावर्यः, श्री अरबिन्दो फाउंडेशन फॉर इंडियन कल्चर, श्री अरबिन्दो सोसाइटी सर्वे अपि कार्यकर्तारः, भवद्भ्यः सर्वेभ्यः अहं धन्यवादान् समर्पयामि। अद्य मया चितः विषयः अस्ति श्री अरविन्देन विरचितेषु गीतानिबन्धेषु वर्तमानाः विशिष्टगुणाः। वयं भगवद्गीतां जानीमः। गीतायाम् 18 अध्यायाः सन्ति, 700 श्लोकाः सन्ति। भगवद्गीतायां श्रीकृष्णः अर्जुनाय उपदेशं करोति, आध्यात्मिकं ज्ञानं ददाति। तथैव वयं जानीमः यत् अस्माकं श्री अरविन्दः एसेज ऑन द गीता इति पुस्तकं लिखितवान् अस्ति। एतस्मिन् पुस्तके गीताविषयकाः 48 निबन्धाः सन्ति। अस्मासु केचन जनाः भगवद्गीतां पठितवन्तः स्मः। केचन जनाः श्री अरविन्दस्य गीतानिबन्धान् पठितवन्तः स्मः। केचन उभयम् अपि पठितवन्तः स्मः। तर्हि एषः अवसरः अस्ति यत्र अहं स्वस्य गीतानिबन्धेषु एसेज ऑन द गीता इति पुस्तके श्री अरविन्दः गीतासम्बन्धी कान् विशिष्टगुणान् उल्लेखयति इत्यस्य विषये अहम् अत्र वक्तुम् इच्छामि। प्रथमम् अस्माभिः चिन्तनीयं यत् विशिष्टम् इत्युक्ते किम्? विशिष्टं स्पेशल इत्युक्ते तस्य निश्चितिः कथं करणीया। एषः गुणः विशिष्टः, एषः गुणः विशिष्टः, कथम् अस्माभिः तत्र निश्चयः करणीयः। तर्हि अत्र अहं प्रथमं वक्तुम् इच्छामि यत् यदा अहं वदामि यत् एते विशिष्टाः गुणाः सन्ति, तदा तत्र तुलनात्मकम् अध्ययनं नास्ति। इत्युक्ते श्री अरविन्दः एतत् लिखितवान्, अन्यः कश्चन किं लिखितवान्,
उभयोः तुलना कृता इति नास्ति। विशिष्टगुणानां चयनार्थम् अहम् अत्र प्रमाणत्रयं 3 पैरामीटर्स अत्र चितवती अस्मि। प्रथमं प्रमाणम् अस्ति गीतायाः विषयः एव। भगवद्गीतायां श्रीकृष्णः अर्जुनाय आध्यात्मिकं ज्ञानं ददाति, पाठयति। किम् अस्ति तत् आध्यात्मिकं ज्ञानम्? एषः विषयः एव श्री अरविन्देन विशिष्टरीत्या प्रकाशे आनीतः अस्ति। तर्हि प्रथमं प्रमाणम् अस्ति भगवद्गीतायाः विषयः एव, आध्यात्मिकः विषयः एव इति प्रथमं प्रमाणम्। द्वितीयं प्रमाणं यत् अहं चिन्तितवती तदस्ति आध्यात्मिकविषयस्य प्रस्तुतीकरणम्। इत्युक्ते एतस्मिन् पुस्तके ये निबन्धाः सन्ति ते कथं लिखिताः सन्ति। गीतायाम् आध्यात्मिकज्ञानं वर्तते, तस्य ज्ञानस्य विषये अत्र प्रस्तुतिः अस्ति श्री अरविन्देन कृता। सा कथं कृता अस्ति प्रस्तुतिः? तर्हि विषयस्य प्रस्तुतीकरणं निबन्धेषु इति अस्ति द्वितीयं प्रमाणम्। विशिष्टगुणानां चयनार्थं सिलेक्शन कर्तुं। तृतीयं प्रमाणम् अस्ति पठितृलेखकयोः मध्ये सम्बन्धः। अहम् एसेज ऑन द गीता पुस्तकं पठामि। श्री अरविन्दः लेखकः अस्ति। मम पठनस्य परिणामतः तत्र मम अपि च श्री अरविन्दस्य मध्ये सम्बन्धस्य स्थापनं भवति। सः सम्बन्धः अपि विशेषः अस्ति। कथं विशेषः? के विशिष्टगुणाः इति अत्र तृतीयं प्रमाणं, पैरामीटर इति अस्ति। तर्हि एषः अस्ति अद्यतन मम वचनस्य सम्पूर्णः विषयः। विशिष्टगुणाः, प्रमाणत्रयम्, आध्यात्मिकज्ञानं, ज्ञानस्य प्रस्तुतिः, पठितृलेखकयोः सम्बन्धः। इदानीम् एकम् एकं प्रमाणं पश्यामः। प्रथमं प्रमाणं गीतायाः विषयः कथं श्री अरविन्देन प्रकाशे आनीतः अस्ति विशिष्टरीत्या। अत्र पुनः बिन्दुत्रयम् अस्ति। त्रयः बिन्दवः सन्ति। विशिष्टगुणाः त्रयः सन्ति। एकम् एकम् अहं वदामि, भवन्तः कृपया शान्त्या शृण्वन्तु। प्रथमः उपबिन्दुः अस्ति समग्रता। गीतायाः आध्यात्मिकं ज्ञानं श्री अरविन्दः समग्रतया विवृणोति, डिस्क्रिप्शन विवृणोति। कथं समग्रता, टोटालिटी इत्युक्ते किं, कथं? तर्हि अहं 10 निमेषाभ्यन्तरे, इन 10 minutes, अहं कः सः गीतायाः विषयः अस्ति समग्रतापूर्णः, तं विषयम् अहं 10 निमेषाभ्यन्तरे अत्र वदामि।
श्री अरविन्दः अस्माकं पुरतः एकं चित्रं निर्माति, एकस्य चित्रस्य निर्माणं करोति। किं तत् चित्रं, किं तत् समग्रं चित्रं? चिन्तयन्तु, पुरुषोत्तमः अस्ति। पुरुषोत्तमः, द सुप्रीम डिवाइन। भवतां या कापि कल्पना स्यात्, या कापि संकल्पना स्यात्, ओ सुप्रीम डिवाइन इत्युक्ते किम्? यत् किमपि ज्ञानं भवेत् तत् चिन्तयतु, पुरुषोत्तमः अस्ति सुप्रीम डिवाइन, परम भगवान्। परम भगवान् एकः एव, वयं जानीमः खलु। परमः भगवान् एकः एव। सः भगवान् पुरुषोत्तमः, तस्य अंशः एकः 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 अंशः इत्युक्ते वयं। गीतायां तस्य नाम अस्ति ईश्वरः इति। तर्हि एषः ईश्वरः इत्युक्ते पुरुषोत्तमस्य अंशः पृथिव्यां जन्म प्राप्नोति, जन्म स्वीकरोति। तर्हि अहं, भवान्, भवती, सः, सा, वयं सर्वे पुरुषोत्तमस्य अंशाः स्मः। श्री अरविन्दो शब्दस्य उपयोगं करोति मल्टिपल इटर्नल सोल। सोल सिंग्युलर एकवचने, मल्टिपल बहुवचनं। तर्हि एकत्वम् अपि अस्ति, पुरुषोत्तमः एकः, बहुत्वं बाहुल्यम् अपि अस्ति, वयं सर्वे मल्टिप्लिसिटी अपि अस्ति। अस्माकम् एषः यः एतत् यत् जन्म अस्ति, मनुष्यजन्म, वयं मन्यामहे ओ अहं तु मनुष्यः, अहं भगवान् नास्मि। किमर्थं? वयं स्मः भगवान्, परन्तु अनुभवः किमर्थं न भवति? कारणम् अस्माकं मनुष्यजन्म अपरा प्रकृत्यां जातम् अस्ति। ततः वयं योगसाधनां कृत्वा पराप्रकृतिं गच्छामः, पराप्रकृत्यां स्थानं प्राप्नुमः। श्री अरविन्दः वदति पराप्रकृतिः पुरुषोत्तमः, तत्र ऐक्यम् अस्ति। भगवतः एव शक्तिः पराप्रकृतिः। तर्हि यदा वयम् अपरातः पराप्रकृतिं गच्छामः, तदा वयं पुरुषोत्तमेन सह तादात्म्यं प्राप्नुमः, संयोगं प्राप्नुमः, ऐक्यं प्राप्नुमः। एतत् अस्ति चित्रं। पुरुषोत्तमः, ईश्वरः, अपरा प्रकृति लोअर नेचर, परा प्रकृति हायर नेचर, तादात्म्यम्, ऐक्यं, यूनियन। एतत् अस्ति वैयक्तिकस्तरे। यत् वैयक्तिकस्तरे, इंडिविजुअल स्तरे यत् भवति, तत् एव वैश्विकस्तरे, कॉस्मिक लेवल भवति। अतः सः वैश्विक विश्वरूपदर्शनस्य अध्यायः अपि गीतायाम् आगच्छति। परन्तु श्री अरविन्दः एतत् चित्रं ददाति। ओ अहं वैयक्तिकस्तरे ज्ञातवान् किं किम् अस्ति गीतायां, परन्तु तद् एव वैश्विकस्तरे अपि अस्ति। तर्हि वैयक्तिकस्तरः, वैश्विकस्तरः, तदनन्तरम् एतावत् एव वा? तर्हि भगवान् बद्धः वा? इस् हि ट्रैप्ड? भगवान् बद्धः वा वैयक्तिकस्तरे वैश्विकस्तरे? न, भगवान् अनन्तः, निस्सीमः, वैयक्तिकं वैश्विकम् अतीत्य, ट्रान्सेंडेंट, सुप्रीम डिवाइन। सः अस्ति पुरुषोत्तमः। सः यदा सृष्ट्यां प्रविशति तदा वयं वदामः क्षर ब्रह्म, the one who is within time, within space, क्षर ब्रह्म।
एते सर्वे गीतायाः पारिभाषिकशब्दाः सन्ति। क्षरब्रह्म, तर्हि क्षरब्रह्मणि एव वा भगवान् बद्धः? न, सः अक्षरः अपि, टाइमलेस, स्पेसलेस। एतत् सम्पूर्णं चित्रम् अस्ति। सः एव पुरुषोत्तमः देहं धृत्वा अवतारः भूत्वा अर्जुनस्य पुरतः श्रीकृष्णः इति नाम्ना स्थितः अस्ति। एतत् अस्ति चित्रं, समग्रं चित्रं, यत्र सर्वे पारिभाषिकाः शब्दाः, टेक्निकल टर्म्स ऑफ द भगवद्गीता, सर्वे पारिभाषिकशब्दाः एकस्मिन् एव चित्रे आगच्छन्ति। परन्तु तदर्थम् एतत् सम्पूर्णं पुस्तकं पठितव्यं भवति, तदा एतत् चित्रं ज्ञायते, सुस्पष्टरीत्या ज्ञायते इति एकम्। द्वितीयः विशिष्टगुणः अस्ति, यः गीतायाः छात्रः भवति, विद्यार्थी इति वदामः, स्टूडेंट ऑफ गीता, सः सम्पूर्णां गीतां पठति, 700 श्लोकान् अपि पठति, 700 श्लोकास् पठति, जानाति अस्तु अत्र एतत् अस्ति तत्र तत् अस्ति, ज्ञानं भवति। तस्य अनन्तरं छात्रस्य मनसि शङ्काः उद्भवन्ति, डाउट्स, क्वेश्चन्स। बहुत्र किं भवति, भगवद्गीतायाः केवलं श्लोकान् स्वीकुर्मः तर्हि विरोधाभासः दृश्यते, विरोधाभासः, कॉन्ट्राडिक्शन। परन्तु श्री अरविन्दः अस्मान् बोधयति एषः विरोधानाम् आभासः अस्ति, केवलं दृश्यते, वस्तुतः कॉन्ट्राडिक्शन, विरोधाभासः नास्ति। कथं नास्ति? अस्माकं मनः प्रश्नं पृच्छति, अस्ति एव खलु कॉन्ट्राडिक्शन, कथं नास्ति? तस्य उत्तरं श्री अरविन्दः ददाति। अहम् एकमेव उदाहरणं ददामि। स्वधर्मः, मां जनाः पृच्छन्ति, अहं गीतां पठितवान्, परन्तु मम एकः प्रश्नः अस्ति, अहं पूर्वतः एव जानामि कः सः प्रश्नः, प्रायशः सर्वेषाम् एषः एव प्रश्नः भवति, अहं कः मम स्वधर्मः इति कथं जानीयाम्? स्वधर्मस्य पालनं करणीयं, परन्तु मम स्वधर्मः कः, अहं कथं जानामि? श्री अरविन्दः अस्मभ्यं शक्तिं प्रददाति, प्रयोगं करोतु। स्वधर्मे दोषाः सन्ति इति गीता अपि वदति, श्रेयान् स्वधर्मो विगुणः, विगुणः इत्युक्ते दोषयुक्तः, सहजं कर्म कौन्तेय स दोषम् अपि न त्यजेत्। तव स्वधर्म पालने दोषः अस्ति, तथापि स्वधर्मम् एव पालयतु इति गीतायाः शिक्षणम् अस्ति। तर्हि अस्माकं भयं भवति, एवं कथं दोषयुक्तं कर्म करणीयं? तर्हि प्रयोगं कृत्वा कृत्वा यतः प्रवृत्तिर्भूतानाम्, अस्माकं यः स्वधर्मः अस्ति सः अपि पुरुषोत्तमात् आगतः अस्ति। वयं सर्वे ईश्वराः स्मः। ईश्वरः यदा जन्म प्राप्तवान् पृथिव्यां, तदा तेन कमपि कश्चन स्वधर्मः चितः, अहम् एतस्मिन् जीवने ईदृशीं प्रगतिं करिष्यामि। श्री अरविन्दस्य साधकाः वदन्ति लाइन ऑफ डेवलपमेंट, इंडिविजुअल लाइन ऑफ डेवलपमेंट। तर्हि स्वधर्मः, यद्यपि स्वधर्मः विगुणः, तथापि सः पालनीयः। पुनश्च विरोधाभासः भवति। आरम्भे 3 अध्याये उक्तं स्वधर्म पालनं करोतु, 18 अध्याये उक्तं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। एवं कथं?
श्रीकृष्णः अयोग्यं वदति वा इति मनुष्यमनः चिन्तयति। तथा नास्ति, तथा नास्ति। श्री अरविन्दः अस्मान् बोधयति भवतः अधिकारित्वं कियत्, अध्यात्ममार्गे भवतः स्थानं कुत्र अस्ति, आरम्भे अस्ति वा, तर्हि स्वधर्मस्य पालनं कुरु। भवान् अध्यात्ममार्गे वर्धनं कृतवान् वा, अग्रे अग्रे गच्छन् अस्ति वा, यदि आम् तर्हि अन्तिमं यत् अस्ति तत्र मनुष्यस्य पुरुषोत्तमेन सह एतावत् तादात्म्यं भवति, ऐक्यं भवति, यत् तत्र तस्मिन् ऐक्ये, तस्मिन् तादात्म्ये, तस्मिन् संयोगे मम इति किमपि अवशिष्टं न भवति। सर्वं भगवतः, सर्वं देवस्य, सर्वं पुरुषोत्तमस्य। अतः तत्र ये मानुषस्तरीयाः ये स्वधर्माः ये धर्माः सन्ति, दोषयुक्ताः, यस्य वयं स्वभावः स्वधर्म वदामः, ते निर्गलन्ति, ते स्वयमेव दूरं गच्छन्ति। कारणं वयं भगवता सह तादात्म्यं प्राप्नुमः। तर्हि स्वधर्मपालनम् आरम्भः अस्ति, सर्वधर्मपरित्यागः इति गीतायाः योगस्य अन्तिमं सोपानम् अस्ति, द लास्ट स्टेप इति अस्ति। एषः केवलम् एकः विरोधाभासः, तस्य निवारणम्। ईदृशाः तु नैके विरोधाभासाः, कॉन्ट्राडिक्शन्स् गीतायां सन्ति। केवलम् उल्लेखं करोमि, विवरणं डिटेलिंग अत्र न शक्यं। जनाः वदन्ति ओ निष्कामकर्म, निष्कामकर्म इति एका प्रसिद्धा फ्रेज अस्ति। जनाः वदन्ति हो गीता इत्युक्ते निष्कामकर्म, गीता इत्युक्ते न, केवलं तावत् नास्ति। श्री अरविन्दः अस्मान् बोधयति ध्येयः कः अस्ति, साधनं किम् अस्ति। पुरुषोत्तमेन सह संयोगः इति ध्येयः अस्ति, तत्र साधनं कामनारहितत्वम् अस्ति। पुनश्च संस्कृतं जानीमः चेत् तत्र अधिका स्पष्टता भवति। नैष्कर्म्यसिद्धिः प्राप्तव्या अस्ति। यदा वयं ज्ञानं प्राप्नुमः, ओ अहं तु भगवतः अंशः अस्मि, मया तु भगवता सह तादात्म्यं प्राप्तव्यम् इति ज्ञानेन सह यदा वयं कर्म कुर्मः, तदा स्वाभाविकतया कामनाः दूरं गच्छन्ति। तर्हि कामनारहितत्वम् इति परिणामः अस्ति। कामनारहितत्वम् एव ध्येयः नास्ति। एतत् सर्वं विशिष्ट, एते सर्वे विशिष्टगुणाः सन्ति, येषां बोधनं, येषां पाठनं श्री अरविन्दः अस्माकं कृते करोति। एकम् अधिकं वक्तुम् इच्छामि। विषयः अस्ति गीतायाः आध्यात्मिकं ज्ञानम् इति प्रमाणं, पैरामीटर। तत्र प्रथमः विशिष्टगुणः गीतायाः अध्यात्मस्य समग्रं चित्रम्। द्वितीयः गुणः समग्रतायाः कारणात् विरोधाभासानां नाशः, निवारणं, शङ्कानां निवारणम्। इदानीं तृतीयः विशिष्टः गुणः, सः अस्ति अनन्य स्पष्टीकरणानि। अनन्य इत्युक्ते यूनिक, यूनिक। यदा अहं वदामि विशिष्टः इत्युक्ते स्पेशल, परन्तु यदा अहं वदामि अनन्यः, न अन्यः, अनन्यः इत्युक्ते यूनिक, तर्हि अनन्य स्पष्टीकरणानि सन्ति श्री अरविन्दस्य गीतानिबन्धेषु। कानि तानि स्पष्टीकरणानि? अहं द्वित्र उदाहरणानि केवलं ददामि। वयं यदि पश्यामः, अत्र कंप्लीट वर्क्स, तर्हि अत्र इंडेक्स दीयते
अत्र उपरि शीर्षकम् अस्ति, फर्स्ट सीरीज सेकंड सीरीज। सेकंड सीरीज मध्ये शीर्षकम् एव अस्ति द सिंथेसिस ऑफ वर्क्स लव एंड नॉलेज। तर्हि वर्क्स लव एंड नॉलेज इत्युक्ते वयं यत् वदामः कर्म भक्तिः ज्ञानम्। एतत् प्रसिद्धं त्रिपुटम् अस्ति, ट्रिप्लेट् प्रसिद्धम् अस्ति भगवद्गीतायाः। बहवः जनाः चिन्तयन्ति, ओ अहं कर्ममार्गम् अनुसरामि वा ज्ञानमार्गम् अनुसरामि वा भक्तिमार्गम् अनुसरामि। श्री अरविन्दः एतत् स्पष्टीकरणं ददाति यत् त्रयः मार्गाः न सन्ति। गीतायाः एकः एव बृहन् मार्गः अस्ति। एकस्य एव मार्गस्य त्रीणि अंगानि सन्ति, आस्पेक्ट्स, त्रीणि अंगानि सन्ति, कर्म ज्ञानं भक्तिः। तर्हि त्रयाणामपि अंगानाम् आस्पेक्ट्स इत्येषां समन्वयः, सिंथेसिस अस्माभिः करणीयः इति कः वदति? श्री अरविन्दः वदति वा श्रीकृष्णः वदति? श्री अरविन्दः बोधयति यत् श्रीकृष्णः एतत् वदन् अस्ति भगवद्गीतायाम्। श्री अरविन्दः स्वस्य नूतनं किमपि न ददाति तस्मिन् पुस्तके। अतः सः स्पष्टीकरणं करोति यत् प्रथमं षट्कं गीतायाः प्रथम अध्यायात् षष्ठ अध्यायपर्यन्तं कर्म ज्ञानम् एतयोः सिंथेसिस समन्वयः अस्ति। सप्तम अध्यायात् द्वादश अध्यायपर्यन्तम् इत्युक्ते गीतायाः द्वितीयं षट्कं, तत्र ज्ञानं भक्तिः एतयोः समन्वयः अस्ति। परन्तु कीदृशं ज्ञानम्? ईदृशं ज्ञानं यत्र कर्मणा सह ज्ञानस्य समन्वयः पूर्वमेव सञ्जातः अस्ति। तर्हि द्वादश अध्यायपर्यन्तं गीतायां श्रीकृष्णः कर्म ज्ञान भक्तिः इत्येतेषां त्रयाणाम् अपि समन्वयः करोति, समाप्तं करोति। तर्हि अवशिष्टेषु अध्यायेषु किम् अस्ति? तत्र डिटेलिंग अस्ति, अधिकं विवरणम्। आरम्भे ये टेक्निकल टर्म्स, पारिभाषिकाः शब्दाः सन्ति, पुरुषः, प्रकृतिः, सत्व, रजस्, तमस्, तर्हि तेषां विषये अधिकं विवरणम् अस्ति। अन्ततो गत्वा अष्टादशे अध्याये सर्वधर्मान् परित्यज्य इत्युक्ते सम्पूर्णः संयोगः, सम्पूर्णं समर्पणं, सम्पूर्णम् ऐक्यम् ईश्वरस्य अपि च पुरुषोत्तमस्य। कस्मिन् स्तरे ऐक्यं? बौद्धिकस्तरे, मनसः स्तरे, इन्द्रियाणां स्तरे, शरीरस्य अपि स्तरे, परन्तु तस्य अधिकं विवरणं गीतायां नास्ति। तत्र एव वयं भगवद्गीतातः आरभ्य श्री अरविन्दस्य पूर्णयोगं प्रति, इंटीग्रल योगा प्रति आगच्छामः, यत्र शरीरस्तरे अपि विशेष योगसाधना भवति। तर्हि एतत् अस्ति अनन्यं यूनिक एक्सप्लेनेशन, अनन्यं स्पष्टीकरणम्, अन्यत्र न लभ्यते, मया तु न प्राप्तम्। अन्यत् एकम् अस्ति, बहूनां जनानां प्रश्नः भवति, ओ द लाइन ऑफ डेवलपमेंट, ये श्री अरविन्दस्य साधकाः सन्ति तेषां कृते एषः प्रश्नः न भवति। लाइन ऑफ डेवलपमेंट इति प्रसिद्धः शब्दः अस्ति, इंडिविजुअल लाइन ऑफ डेवलपमेंट। एतस्मिन् जीवने मम वैयक्तिक आत्मा एतां प्रगतिं कर्तुम् इच्छति, अतः अहम् अत्र अस्मि, आगामी जीवने नूतनां प्रगतिं करिष्यामि इति वयं मन्यामहे स्वाभाविकतया। परन्तु सर्वेषां कृते तादृशी मानसिकता पूर्वतः एव सज्जा नास्ति। तत्र श्री अरविन्दः स्पष्टीकरणं ददाति। भगवद्गीतायाम् एतत् अस्ति यत् वैयक्तिकस्तरे यः इंडिविजुअल ईश्वरः भवति
सः अनन्यः यूनिक् भवति। कथं? सः कोट्स् ददाति गीतातः, श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। तर्हि यः पुरुषः, यः ईश्वरः अस्ति, सः श्रद्धामयः अस्ति, सः एव सः अस्ति। पुनश्च सः अध्यायानां योजनं करोति परस्परं। श्रद्धामयोऽयं पुरुषः इति 17 अध्याये उक्तं। 15 अध्याये किम् उक्तं? शरीरं यत् अवाप्नोति यच्चाप्युत्क्रामतीश्वरः। ईश्वरः अस्ति वैयक्तिकस्तरीयः आत्मा इति अस्माकं भाषायां वयं वदामः। सः वैयक्तिक आत्मा शरीरं स्वीकरोति, शरीरं त्यजति, परन्तु आत्मा तु आगामी जीवनं प्रविशति। तदा गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् इति 15 अध्याये श्लोकः अस्ति। यथा वायुः पुष्पतः सुगन्धं स्वीकृत्य अग्रे गच्छति, पुष्पं तु तत्र एव भवति, वायुः अग्रे गच्छति। पुष्प बीजतः पुष्पस्य जन्म भवति, पुष्पस्य मृत्युः भवति, परन्तु पुष्पस्य सुगन्धः अग्रे यथा गच्छति तथा अस्माकं ईश्वरः एतस्मिन् जीवने ये अनुभवाः सन्ति तेषां स्वीकरणं करोति, तदनन्तरम् अग्रे गच्छति। इत्युक्ते एषः अनन्यः यूनिक् अस्ति इति अनन्यं स्पष्टीकरणम् अस्ति। एतत् यदा वयं स्पष्टीकरणं पठामः तदा एव सर्वेषां विरोधाभासानां शङ्कानां निवारणं भवति। तदा एव अहम् इदानीं सम्यक्तया गीतां ज्ञातुं शक्नोमि इति भावः तदा एव भवति। तथैव एकम् अनन्यं स्पष्टीकरणं सः ददाति। मनुष्यजन्म विभूतिः अवतारः। एतेषु त्रिषु अपि कः भेदः अस्ति? कथं सः भेदः अस्ति? वयम् ईदृशं चिन्तनं स्वेन एव न कुर्मः। श्री अरविन्दः चिन्तनं कारयति अस्मत् द्वारा। तर्हि वयं चिन्तयामः, अर्जुनः अस्ति, सः मनुष्यः, तस्य पुरतः श्रीकृष्णः अस्ति, सः अवतारः। कः भेदः? उभयोः अपि शरीरम् अस्ति, उभयोः अपि बुद्धिः अस्ति। सः तु वदति वृष्णीनां वासुदेवोऽस्मि, पाण्डवानां धनञ्जयः, अहं त्वम् अस्मि इति श्रीकृष्णः अर्जुनं वदति। पश्यतु, तर्हि मनुष्यजन्म अवतारः। श्री अरविन्दः स्वस्य वचनं न ददाति, भगवद्गीतायाः श्लोकान् प्रति सः निर्देशं करोति। सः वदति प्रकृतिं स्वाम् अधिष्ठाय इति एकं। द्वितीयं प्रकृतिं स्वाम् अवष्टभ्य। एषः संस्कृतस्य विषयः अस्ति। संस्कृतं ज्ञात्वा एतद् ज्ञातव्यं, परन्तु वयं संस्कृतं न जानीमः। तथापि श्री अरविन्दः स्वस्य गीतानिबन्धेषु एतस्य स्पष्टीकरणं ददाति। यः अवतारः अस्ति तस्य प्रकृतिः तस्मिन् अधिष्ठिता अस्ति। इत्युक्ते सः सम्पूर्णः प्रकृतेः स्वामी अस्ति तत्र। परन्तु मनुष्यजन्म यः अस्ति सः प्रकृतेः सेवकः अस्ति, गुलाम अस्ति। सः स्वामी नास्ति। योगसाधनां कृत्वा स्वामी भवति, तदा वयं वदामः ओ एषः मनुष्यः तु योगी अस्ति। परन्तु यावत्पर्यन्तं सः योगी नास्ति तावत्पर्यन्तं सः सामान्यः मनुष्यः अस्ति। तर्हि सः स्वस्य एव प्रकृत्या निबद्धः अस्ति। ही इज बाउंड बाय हिज ओन नेचर। एषः अस्ति भेदः मनुष्यजन्म अवतारजन्म एतयोर्मध्ये। तथैव विभूतिः। विभूतिः इत्युक्ते किम्? किमपि विशिष्टं। विभूतियोगः इति 10मः अध्यायः अस्ति। तत्र भगवान् वदति, श्रीकृष्णः वदति, ओहो अहम् एषः अस्मि, अहं सः अस्मि, यत् यत् विभूतिमत् सत्वं श्रीमत् ऊर्जितं वा, यत् यत् विभूतिमत् अस्ति, स्पेशल् अस्ति, तत्तत् अहम् अस्मि इति कथं?
तर्हि कः भेदः विभूतिः योगी एतयोर्मध्ये? तर्हि श्री अरविन्दः वदति विभूतिः स्वस्मिन् वर्तमानस्य भगवतः विषये जागृतः स्यात् एव इति न। इत्युक्ते मयि कानिचन विशिष्टगुणाः स्युः, परन्तु ते गुणाः भगवतः सान्निध्यस्य कारणात् आगताः इति मम ज्ञानं यदि नास्ति, तर्हि अपि अहं विभूतिः तु भवितुं शक्नोमि। कारणं भगवान् ददाति, स्पेशल क्वालिटीस् ददाति। तर्हि अस्माकम् आनन्दः भवति, ओ कियान् गभीरः विचारः अस्ति, कियान् सुन्दरः विचारः अस्ति। मनुष्यजन्म, योगी, विभूतिः, अवतारः, चत्वारः सन्ति, चतुर्षु अपि परस्परं भेदः कः इति स्पष्टीकरणम् अहं यावत् दृष्टवती अस्मि तावत् केवलं श्री अरविन्दः दत्तवान् अस्ति। अहम् अन्यत्र इदानीं पर्यन्तं न दृष्टवती। एतत् आसीत् प्रथमं प्रमाणं गीतायाः विषये विशिष्टगुणाः, आध्यात्मिकज्ञानस्य समग्रता, शङ्कानां विरोधाभासानां निवारणम्, अनन्यस्पष्टीकरणानि इति प्रथमं प्रमाणं समाप्तम्। इदानीं द्वितीयं प्रमाणं तत् अस्ति विषयस्य पुस्तके प्रस्तुतिः कथं कृता अस्ति, द प्रेजेंटेशन ऑफ द टॉपिक इन द बुक। एतत् प्रमाणम्, एतत् पैरामीटर अस्ति। तर्हि प्रस्तुतिकरणे के विशिष्टगुणाः सन्ति एकमेकं पश्यामः। प्रथमं तु अहम् आत्मानं प्रश्नं करोमि, किम् एतत् पुस्तकं गीता निबन्धानाम् एसेस् ऑन द गीता इति पुस्तकं, किम् एतत् पुस्तकं भाषान्तरम् अस्ति गीतायाः श्लोकानां? किम् उत्तरं? अस्ति, तत्र भाषान्तरं लभ्यते, परन्तु ततोपि अधिकं किमपि तस्मिन् पुस्तके अस्ति। तर्हि भाषान्तरम् अस्ति, परन्तु ततोपि अधिकं। किम् एतत् पुस्तकं भाष्यम् अस्ति? भाष्यम् इत्युक्ते कमेण्टरीस्। बहवः गुरवः कमेण्टरीस् भाष्यं ददाति। भाष्यम् इत्युक्ते एषः गीतायाः अध्यायः, एतस्य अध्यायस्य कृते एतत् भाष्यम्, एवं सरलं तद् गच्छति। तर्हि एकतः 18 अध्यायाः, एकतः 18 भाष्याणि, एवं सरलं गच्छति परस्परं। तथा अस्ति वा? आम् अस्ति, परन्तु ततोपि अधिकं किमपि अस्ति। अहं सम्पूर्णं पुस्तकं पठित्वा मम विचारान् वदन्ती अस्मि। तर्हि ततोपि अधिकं किम् अस्ति? भाषान्तरं, भाष्यं, ततोपि अधिकम् एतत् एकं मुक्तं लेखनम् अस्ति, फ्री एसे रैटिंग। सत्यमेव यत् वयं वदामः एसे रैटिंग, यत् मनसि अस्ति तत् सर्वं लेखनीयम्। किञ्चित् चिन्तयामः, वयं यदा छात्राः आस्म विद्यालये, वयं स्टूडेंट्स् छात्राः आस्म, कथं निबन्धान् लिखामः स्म? विषयः अस्माकं भवति स्म वा? न, विषयः तु अन्यः। वयं विषयस्य निर्मितिं न कुर्मः। विषयः कश्चन ददाति, विषयं ददाति, तस्मिन् विषये यत् पूर्वतनं ज्ञानम् अस्ति तदपि वयं लिखामः। ततोपि अधिकं मम ये विचाराः सन्ति ते अपि लिखामः। तेषां विचाराणाम् आधारेण अहं नूतनं किमपि चिन्तयामि, तदपि वयं निबन्धेषु लिखामः। श्री अरविन्दस्य गीता निबन्धाः एतादृशाः एव सन्ति। तत्र श्रीकृष्णः गीतायां किं वदति?
इत्यपि ज्ञानमस्ति। गीताश्लोकेषु मध्ये मध्ये रीडिंग बिटवीन द लाइन्स इति अस्माभिः किं करणीयं तदपि श्री अरविन्दः तत्र लिखति। पुनश्च तत्र आधुनिकजीवने मया सह भगवद्गीतायाः कः सम्बन्धः इति यत् विशेषमस्ति स्पेशल, तत् अपि श्री अरविन्दः स्वस्य निबन्धेषु लिखति, स्वस्य इंटरप्रिटेशन अपि ददाति। अहं तु चिन्तयामि लेखकस्य अपि अपेक्षया श्री अरविन्दः स्वस्य लेखनद्वारा अस्माकं शिक्षकः भवति। आरम्भे अहम् उक्तवती पठितृलेखकयोः सम्बन्धः, शनैः शनैः एषः सम्बन्धः छात्रशिक्षकयोः सम्बन्धः भवति। वयं छात्राः भवामः, न केवलं पठितारः इति। तत्र सम्बन्धस्य स्थापनं भवति, सम्बन्धस्य स्तरः वर्धते। चिन्तयन्तु, श्री अरविन्दस्य छात्राः भवितव्यम् अस्माभिः। तत्र वेनस्डे क्लासेस् चलन्ति स्म। डिवैन् मदर् बुधवासरे पाठयति स्म। कल्पनां कुर्मः, यदि वयं तत्र भवामः तर्हि कथं। तथैव अत्र केवलं पुस्तकद्वारा वयं श्री अरविन्दस्य छात्रः भवामः। एतत् परमभाग्यम् अस्ति, एतत् सौभाग्यं भवति अस्माकम्। एतत् विशेषमस्ति, यत्र लेखकः यः सः एव शिक्षकः अपि भवति, एषः विशिष्टगुणः अस्ति एसेस् आन् द गीता इति पुस्तकस्य। ततोपि अग्रे अहं वदामि, एषः पुस्तकं न, अहं तु वदामि ग्रन्थः। एषः ग्रन्थः एकम् आश्चर्यमस्ति। किं कारणं पृच्छतु। कारणम् एकतः अस्ति मुक्तं लेखनम्, एसे रैटिंग, परन्तु अपरतः यदि पश्यामः तर्हि गीतायाः 700 अपि श्लोकानाम् अत्र उल्लेखः लभ्यते। बहुत्र स्थानेषु प्रत्यक्षः उल्लेखः, बहुत्र स्थानेषु अप्रत्यक्षः, परन्तु अहं भगवद्गीतां कंठस्थीकृत्य मेमोरैस् कंठस्थीकृत्य अनन्तरम् एतत् पुस्तकम् आरम्भतः अन्तपर्यन्तं पठितवती। अतः प्रतिवारम् अहं ज्ञातुं शक्तवती, ओ एतत् स्पष्टीकरणम् इत्युक्ते गीतायाः एषः श्लोकः इति। अहं पश्यामि चेत् सर्वे श्लोकाः अत्र सन्ति इति कथं शक्यम्। अस्माकं दृष्ट्या एतत् कठिनम्, अस्माकं दृष्ट्या एतत् एकम् आश्चर्यं, परन्तु श्री अरविन्दस्य दृष्ट्या एतत् एकं लघु कार्यम् इति मन्तव्यं। कारणं वयं जानीमः, सः श्री अरविन्दः अस्ति, सः सामान्यः नास्ति। परन्तु मम दृष्ट्या एतत् पुस्तकम् एकम् आश्चर्यमस्ति इति द्वितीयः विशिष्टगुणः। तृतीयः अस्ति एसेस् आन् द गीता इति पुस्तकं, तस्य स्तरः आध्यात्मिकः अस्ति। इत्युक्ते किम्? वयं जानीमः श्री अरविन्दस्य शब्दे, उक्ते शब्दे, यः वाण्या निर्गतः शब्दः तस्मिन्नपि, परन्तु लिखिते शब्दे अपि श्री अरविन्दस्य एका विशेषा शक्तिः अस्ति। वयं कथं जानीमः? कश्चन उक्तवान् वा कश्चन उक्तवान् न श्रद्धां स्थापयतु, श्री अरविन्दस्य शब्दे शक्तिः अस्ति इति कश्चन उक्तवान्, अतः वयं श्रद्धां स्थापयामः? न, अस्माकम् अनुभवः अस्ति, बहूनां जनानाम् अनुभवः अस्ति। कः सः अनुभवः? वयं सम्पूर्णं पुस्तकं न,
एकं निबन्धम् अपि पठामः तर्हि अपि मया किमपि ज्ञानं सम्पूर्णत्वेन प्राप्तम् इति अनुभवः भवति। सम्पूर्णं पुस्तकं न पठितव्यम्, एकः एव निबन्धः पठितव्यः, तथापि मया किमपि सम्पूर्णत्वेन प्राप्तम् इति अनुभवः भवति। एकं निबन्धं किमर्थं पठन्ति? एकं परिच्छेदं पठन्तु, सः दिवसः उत्तमः गच्छति, व्याप्यते उत्तमरीत्या। कारणं तत्र श्री अरविन्दस्य आध्यात्मिकी शक्तिः अस्ति। श्री अरविन्दस्य अस्माकं कृते, अस्माकम् आध्यात्मिक उत्क्रान्तेः कृते, फार् अवर् स्पिरिचुवल् इवोल्यूशन्, श्री अरविन्दस्य यत् साहाय्यमस्ति तत् साहाय्यम् एतेषु निबन्धेषु बद्धमस्ति। अतः श्री अरविन्दस्य शब्दे शक्तिः अस्ति। वयं श्री अरविन्देन सह प्रत्यक्षं न मिलामः, परन्तु पुस्तकद्वारा श्री अरविन्दस्य शक्तिं प्राप्नुमः। अतः एषः ग्रन्थः आध्यात्मिकः अस्ति। आध्यात्मिकः इत्युक्ते तस्य पारायणं करणीयं भवति, पुनः पुनः पठनम्। आध्यात्मिकः इत्युक्ते यदि कश्चन चिन्तयति अहं भगवद्गीतां न पठामि, केवलम् एसेस् आन् द गीता पठामि, अस्तु, चिन्ता नास्ति। भगवद्गीतां न पठतु, केवलम् एतत् पुस्तकं पठतु, तर्हि अपि पठितुः भवतः आध्यात्मिकः लाभः, प्रगतिः च भविष्यति। अतः एषः ग्रन्थः आध्यात्मिकः ग्रन्थः अस्ति। एतत् तु विशेषत्वम् अस्ति। विशिष्टगुणेषु एषः प्रमुखतमः गुणः अस्ति। प्रत्येकं निबन्धः स्वरीत्या परिपूर्णः अस्ति। तस्य अपि किञ्चित् स्वरूपमस्ति। आरम्भे प्रायशः प्रत्येकं निबन्धस्य आरम्भे श्री अरविन्दः किञ्चित् पार्श्वभूमिं ददाति, बैक्ग्रौण्ड्। श्रीकृष्णस्य अर्जुनस्य संवादः चलति, अत्र श्री अरविन्दस्य निबन्धाः अपि समान्तरेण चलन्ति। प्रत्येकं निबन्धस्य आरम्भे कुत्र आगच्छति एषः संवादः, तत्र अर्जुनस्य स्थितिः का अस्ति, श्रीकृष्णः किं वदिष्यति, तस्य चित्रं, पार्श्वभूमिम् आरम्भे भवति। तदनन्तरं एनं निबन्धम् अहं कया दृष्ट्या पठिष्यामि, तस्य कृते ओरियेण्टेशन् इति वदामः, मेण्टल् ओरियेण्टेशन्, मानसिकसज्जतां श्री अरविन्दः अस्माकं कृते कारयति। इत्युक्ते प्रथमतः 6 अध्यायपर्यन्तं भावः भिन्नः अस्ति, 7तः 12 अध्यायपर्यन्तं भावः परिवर्तते, सूक्ष्मः भवति भावः, तरलः भवति। पुनः तृतीये षटके अन्तिमे 13तः 18 अध्यायपर्यन्तं पुनः अस्माभिः भिन्नरीत्या, भिन्नदृष्ट्या तत्र द्रष्टव्यं भवति। कः सः भावः, कस्यां मानसिकस्थित्यां स्थित्वा अहं निबन्धान् उत वा अध्यायान् पठामि इत्यस्य ओरियेण्टेशन् श्री अरविन्दः प्रत्येकं निबन्धे करोति। सः अस्मान् प्रेरयति, भवान् एवं चिन्तयतु, भवान् तथा चिन्तयतु। केवलं श्रीकृष्णः वदति अतः भवन्तः विश्वासं करोतु, एतत् नास्ति। अतः सः समग्रेण वदामि चेत् श्री अरविन्दः बुद्धिचालनं कथं करणीयम् अस्माभिः एतत् अपि प्रत्येकं निबन्धे पाठयति। एषः अपि एकः विशिष्टः गुणः अस्ति। तृतीयं प्रमाणम्, अन्तिमं प्रमाणं पठितृलेखकयोः सम्बन्धः। अहम् आरम्भे उक्तवती
प्रमाणत्रयम् अस्ति। तत्र एतत् तृतीयं प्रमाणं। मध्यान्तरे वयं दृष्टवन्तः कथं पठितृलेखकयोः सम्बन्धः अनन्तरं छात्रशिक्षकयोः सम्बन्धः भवति। From reader we become a student. From writer Sri Aurobindo becomes a teacher. इदानीं श्री अरविन्दः अस्माकं गुरुः भवति। शिक्षकः भिन्नः, गुरुः भिन्नः। गुरुः भूत्वा श्री अरविन्दः अस्मान् शिष्यान् सत्यमेव मार्गेण नयति। कथं नयति? एषः अन्तिमः एकः विशिष्टः गुणः अस्ति। भगवद्गीतायाः मार्गे ततोपि अग्रे पूर्णयोगस्य मार्गपर्यन्तं श्री अरविन्दः अस्मान् कथं नयति? अहं केवलं मम अनुभवस्य आधारेण वदन्ती अस्मि। किं भवति? वयं यथा गीतां पठामः, भगवद्गीतां पठित्वा ओ श्रीकृष्णः कीदृशः स्यात्, ओ अर्जुनः कीदृशः स्यात् इति अस्माकं मनसः पृष्ठे पार्श्वभूमौ चिन्तनम् आरभते। शनैः शनैः वयं गीतायां स्नेहं कुर्मः, गीतायाम् आदरं कुर्मः, परन्तु शनैः शनैः तत् समान्तरेण श्रीकृष्णे अपि स्नेहं कुर्मः, श्रीकृष्णे अपि आदरं कुर्मः। प्रीतिः गीतां प्रति केवलं न, श्रीकृष्णं प्रति अपि अस्माकं प्रीतिः भवति। तथैव सिमिलर्ली, तथैव यथा वयं एसेस् ऑन् द गीता पठामः, तथा शनैः शनैः ओ गीतायाः विषयः एतावान् गभीरः, सुन्दरः, मधुरः, तस्य लेखनं कुर्वन् लेखकः कीदृशः स्यात्? श्री अरविन्दः इति कीदृशी व्यक्तिः स्यात् उत वा कीदृशः भगवान् स्यात्? यावत् अधिकं वयम् एतत् पुस्तकं पठामः, तावान् अधिकः आदरः, तावती प्रीतिः, प्रेम, स्नेहः अस्माकं श्री अरविन्दं प्रति वर्धते। न केवलं तावत्, वयं जानीमः श्री अरविन्दः एका चेतना अस्ति, द कॉन्शियसनेस। श्री अरविन्दः केवलं व्यक्तिः नास्ति, वयं जानीमः। कॉन्शियसनेस इति श्री अरविन्देन एव लिखितः, उक्तः, उपयोक्तः शब्दः अस्ति। कॉन्शियसनेस संस्कृते चेतना इति तस्य भाषान्तरं शक्यम् इति अहं मन्ये। श्री अरविन्दः एका चेतना अस्ति। श्री अरविन्दः अस्माकं प्रथमं गीतायाः चेतनायां प्रवेशं कारयति। भगवद्गीता एकं सजीवं सत्यम् अस्ति इति अनुभवः श्री अरविन्दस्य कारणात् अस्माकं अन्तः भवति। भगवद्गीता ग्रन्थः नास्ति केवलं, भगवद्गीता केवलं रुक्षं तत्त्वज्ञानं केवलं नास्ति, तत् एकं सजीवम्, इदानीम् अपि यत् जीवत् अस्ति तत् सत्यम् अस्ति। श्रीकृष्णः अपि एका चेतना अस्ति, सः केवलं मूर्तिः नास्ति, सः ततोपि अधिकं किमपि अस्ति। कॉन्शियसनेस, श्रीकृष्णः इत्यपि एकः कॉन्शियसनेस अस्ति, चेतना अस्ति। अस्माकं गीतायाः चेतनायां प्रवेशः भवति इत्युक्ते श्रीकृष्णस्य चेतनायाम् अपि प्रवेशः भवति। तेन साकं
तेन सह तस्य समान्तरेण श्री अरविन्दस्य चेतनायाम् अपि अस्माकं प्रवेशः भवति। एसेज ऑन द गीता पुस्तकं पठित्वा श्री अरविन्दः तस्य चेतना सह कॉन्शियसनेस अस्माकं कृते सजीव चेतना सजीव कॉन्शियसनेस भवति। सत्यमेव वयं श्री अरविन्दस्य चेतनायां जीवनं जीवितुम् आरम्भं कुर्मः इति अस्मासु एसेज ऑन द गीता इति पुस्तकस्य पठनस्य परिणामः भवति। लाभः कः? लाभः एषः एव, श्री अरविन्देन सह आन्तरिकः आध्यात्मिकः सम्बन्धः एतत् अनन्यमस्ति। जीवनानि जीवामः तथापि एतत् लभ्यते वा न वा? एतस्मिन् जीवने अस्माभिः एतत् प्राप्तमस्ति। एतत् अस्माकं ट्रेशर्, ऐश्वर्यम् अस्ति, खजाना, ट्रेजर् एतत् एव अस्ति। तर्हि एषः तु विशेषविशेषगुणः अस्ति, श्री अरविन्दस्य चेतनायां प्रवेशः, श्री अरविन्देन सह अस्माकम् आन्तरिकः आध्यात्मिकस्तरीयः सम्बन्धः। श्वः एतस्य श्री अरविन्दस्य जन्मदिवसः अस्ति। श्री अरविन्दस्य जन्मदिवसः इत्युक्ते सः श्री अरविन्दः यः अस्मासु वर्तते तस्य अस्माकं हृदयस्थस्य श्री अरविन्दस्य जन्म, एषः अस्माकमपि जन्मदिवसः अस्ति। श्री अरविन्दे वयं भगवन्तं पश्यामः, गुरुं पश्यामः, पितरं फादर् पितरं पश्यामः, बन्धुं ब्रदर् बन्धुं पश्यामः, सुहृदं मित्रं फ्रेंड मित्रं पश्यामः। तर्हि श्वः जन्मदिवसः यः अस्ति तदर्थं किमपि इष्टव्यम्, ऐ वाण्ट् समथिङ्ग्, सम् गिफ्ट् फार् द बर्त्डे। बालकः यथा पृच्छति तथैव भक्तः भगवन्तं पृच्छति। तथैव अस्माभिः अपि श्री अरविन्दः प्रष्टव्यः, हे श्री अरविन्द, श्वः मम कृते किम् इच्छामि, किमपि इष्टव्यं। तर्हि एतत् एकं प्रष्टुम् इच्छां कर्तुं शक्यं यत् मम कृते एसेज ऑन द गीता इति पुस्तकं पठित्वा भवतः चेतनायां, श्री अरविन्दस्य भवतः चेतनायां प्रवेशं ददातु। तस्मात् एतस्मिन् एव जीवने अहं पूर्णयोगस्य, इंटीग्रल योगा इत्यस्य अपि अनुसरणं कर्तुम् अधिकारित्वं प्राप्स्यामि। I will become prepared to follow the integral yoga of the Divine Mother and Shri Aurobindo. This is something which we can ask as a gift for tomorrow's birthday, and we should ask something for ourselves because it is something which is worth asking. एतावत् उक्त्वा मम वचनम् अत्र समापयामि। भवन्तः सर्वे शान्त्या मम वचनं श्रुतवन्तः, अतः भवद्भ्यः बहवः धन्यवादाः। यदि भवतां केचन प्रश्नाः सन्ति, इफ् यू हैव एनी क्वेश्चन्स्, तर्हि अत्र चैट् बाक्स् मध्ये लिखन्तु। कयापि भाषया चलिष्यति, आङ्ग्लं, हिन्दी। भवत्यै बहुशः धन्यवादः। कानिचित् केचन प्रश्नाः सन्ति चेत् पश्यामः। Let's see if there are some questions. Okay, so I don't think any questions coming up. So we can end it here. Okay. धन्यवादः।
धन्यवादाः। सर्वेभ्यः श्रोतेभ्यः च धन्यवादान् ज्ञापयामि।